प्रधानमंत्री नरेंद्र मोदी अद्य आंध्र प्रदेश से कुर्यात् यात्रां पालनाडु जनपदे राष्ट्रीय जनतांत्रिक संयुते निर्वाचन सभायां प्रतिभागं कुर्यात् असौ तत्र जनसभां अपि संबोधयेत्। निर्वाचन आयोग पक्षतः स्वतंत्र निष्पक्ष निर्वाचनम आलक्ष्य विहितायाः घोषणायाः अनन्तरं निर्वाचन पराः दलीय क्रियाकलापाः तीव्रताम् अवाप्तवन्तः। टीडीपी अथ जनसेना इति दलद्वयम् आगामि सामान्य निर्वाचनम् आधृत्य घोषणापत्रं विमोचयेताम् अद्य। अन्य दलानि अपि विशेष प्रचारम् आरब्धवन्तः। सप्तसु चरणेषु लोकसभा निर्वाचनस्य आयोजनस्य निर्वाचन आयोग घोषणायाः राजनीतिक दलैः स्वागतं कृतम्। प्रधानमंत्री नरेंद्र मोदी सुशासनस्य सेवा प्रदानस्य च आश्वस्तिपरस्य समुद्घोषस्य आधारेण जनतां प्रार्थयेयम् इति उक्तवान्। अन्यानि दलानि अपि अवदन् लोकतंत्रस्य बृहदुत्सवः एषः। रशिया देशे राष्ट्रपति निर्वाचनार्थं जायमानस्य मतदानस्य अन्तिमदिवसः अद्य। व्लादिमीर पुतिन इत्यसौ पुनरपि शासने स्यात् समारूढः इति पुनरपि प्रबला सम्भावना। तावत् रशिया देशेन युक्रेन देशः निर्वाचनं बध्नाति इति आरोपितम्। अथ क्रीडा वार्तासु। वुमेन्स प्रीमियर लीग इत्यस्या अंतिमा निर्णायिका च स्पर्धा अद्य राजधान्याः नवदिल्ल्याः अरुण जेटली क्रीडांगणे दिल्ली कैपिटल्स रॉयल चैलेंजर्स बेंगलुरु इत्येतयोः दलयोः मध्ये स्यात् क्रीडितः। अभिवादये, अहमस्मि नारायण दत्त मिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। सप्तसु चरणेषु लोकसभा निर्वाचनस्य आयोजनस्य निर्वाचन आयोग घोषणायाः राजनीतिक दलैः स्वागतं कृतमस्ति। प्रधानमंत्री नरेंद्र मोदी तावत् अद्य आन्ध्रप्रदेशस्य यात्रां कुर्यात्। पालनाडु जनपदे असौ राष्ट्रिय जनतांत्रिक संयुतेः निर्वाचन सभायाम् अपि प्रतिभागं कुर्यात्, तत्र असौ एकां जनसभाम् अपि संबोधयेत्। भारत निर्वाचनायोगः ह्यः लोकसभा निर्वाचनेभ्यः दिनांक घोषणां विहितवान्। देशस्य 53-50 लोकसभासनेभ्यः सप्तसु चरणेषु मतदानं भविष्यति। अथ परिणामः जून मासस्य चतुर्थे दिनांके सम्मुखी भविष्यति। आद्ये चरणे मतदानं एप्रिल मासस्य 21 दिनांके द्वाविंशति राज्यानां 2,100 लोकसभासनेभ्यः अनुष्ठीयेत। आहत्य 22 राज्येषु केन्द्रशासित देशेषु च अरुणाचल प्रदेश बिहार असम छत्तीसगढ़ मध्य प्रदेश महाराष्ट्र मणिपुर मेघालय मिजोरम नागालैंड राजस्थान सिक्किम तमिलनाडु त्रिपुरोत्तरो प्रदेश उत्तराखंड पश्चिम बंगाल अंडमान निकोबार जम्मू कश्मीर लक्षद्वीप पुडुचेरी इत्येतानि सम्मिलितानि सन्ति। द्विचरणयोः मतदानं चतुर्षु कर्नाटक राजस्थान त्रिपुरा मणिपुर राज्येषु भवेत्। त्रिचरणयोः तावत् द्वयोः छत्तीसगढ़ासम राज्ययोः मतदानं स्यात्। चतुश्चरणेषु ओडिशा मध्यप्रदेश झारखंड राज्येषु मतदानं अनुष्ठितं स्यात्। पञ्चसु चरणेषु महाराष्ट्र जम्मू कश्मीर राज्ययोः मतदानानुष्ठानं भवेत्। सप्तसु चरणेषु च उत्तरप्रदेश बिहार पश्चिम बंगाल राज्येषु मतदानं स्यात् इति अवधेयास्पदम्। प्रधानमंत्री नरेंद्र मोदी ह्यः स्वलेखागते सामाजिके एक्स पटले लिखितवान् यत् लोकतंत्रस्य बृहत्तम पर्व समागतम् अस्ति। निर्वाचनायोगेन ऐषमः लोकसभा निर्वाचनस्य दिनांक घोषणा कृता। बीजेपी एनडीए इति निर्वाचनार्थं पूर्णतः सज्जम् अस्ति। सुशासन जनसेवे च आलक्ष्य स्वपथ लक्ष्याधृताः वयं जनता जनार्दनस्य मध्ये गच्छामः। मम पूर्णः विश्वासः यत् 40,100 परिवारजनानां 90 मतदातॄणां पूर्णः स्नेहः आशीर्वादः च अस्मभ्यं सततं तृतीयवारं लभ्येत। लोकसभा निर्वाचन दिनांक घोषणायाः पश्चात् उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः सामाजिक पटले एक्स इत्यत्र लिखितवान् यत्
विश्वस्य बृहत्तम लोकतंत्रे भारते अद्य प्रभृति प्रारभ्यमाणे महापर्व सामान्य निर्वाचने भवतां समेषां मतदातॄणां हृदा अभिनंदनम्। आदरणीय प्रधानमन्त्रिणः नरेन्द्र मोदी वर्यस्य संकल्पैः समन्वयने अद्य समस्त देशे जनगणस्य मनः फिर एक बार मोदी सरकार इति घोषेण ओतम प्रोतम च अस्ति। जनता जनार्दनस्य आशीर्वादेन अब की बार एनडीए 400 पार इत्येतस्य संकल्पस्य सिद्धिः अवश्यं प्राप्स्यते। भवन्तः सर्वे अपि मतदातारः एतस्मिन् महायज्ञे मतदान रूपं आहुतिं प्रदाय इमं सफलीक्रियासुः भारतमाता विजयताम्। लोकसभा निर्वाचन दिनांक घोषणायाः परमेव विजय विश्वासं प्रदर्शयन् भाजपा इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः सामाजिकान्तर्जालस्य एक्स पटले लिखितवान् यत् अहं निर्वाचनायोगेन विहितायाः ऐषमः लोकसभा निर्वाचनस्य घोषणायाः स्वागतं करोमि। निर्वाचनं लोकतन्त्रस्य बृहत्तमः उत्सवः अस्ति। एतद्धि देशं प्रदेशाञ्च विकास सुशासनपथि अग्रेसारणस्य माध्यमभूतमस्ति। अहं समग्रराष्ट्रस्य जनतायै लक्षसंख्यायां मतदानम् अनुष्ठातुं विश्वस्य बृहत्तम लोकतन्त्रस्य आधारभूमेः अतोऽपि दृढीकरणाय च आह्वानं करोमि। आदरणीय प्रधानमन्त्री नरेन्द्र मोदी वर्यस्य नेतृत्वे भाजपा इत्येतत् दलं बृहत्स्तर समन्वितेन बहुमतेन प्रशासने भविष्यति। आगामि पञ्चवर्षेभ्यः च जनाकांक्षाः पूरयितुं कटिबद्धभावेन कार्यं करिष्यति इति। लोकसभा निर्वाचनस्य दिनांकगत घोषणायाः पश्चात् कांग्रेस दलस्य राष्ट्रीय अध्यक्षः मल्लिकार्जुन खड्गे सामाजिकान्तर्जालगते एक्स पटले लिखितवान् ऐषमः लोकसभा निर्वाचनं भारताय न्यायस्य द्वारं उद्घाटयिष्यति। लोकतन्त्रं संविधानं च निरंकुशतायाः रक्षणाय संभवतः अयं अन्तिमः अवसरः स्यात्। वयं भारतस्य जनैः सार्धं मिलित्वा द्वेषं लुण्ठनं निर्योजनतां महार्हतां अत्याचारं च विरुध्य योत्स्यामहे। हस्तः परिवर्तयेत् स्थितिम्। दिल्ल्याः मुख्यमंत्री अरविंद केजरीवालः राउज एवेन्यू इत्याख्यात न्यायालयात् किञ्चित् शैथिल्यम् अवाप्तवान्। प्रवर्तन निदेशालयेन वस्तुतः दिल्लीगत मध्य नीति भ्रष्टाचार प्रकरणे प्रेषिताधिसूचनाक्रमस्य अवहेलना विरुद्धं याचिका तत्र प्रस्तुता आसीत्। तावत् केजरीवालस्य अधिवक्ता न्यायालये उक्तवान् यत् यादृशं विविध गतधारान्तः प्रकरण जातं केजरीवाल विरुद्धं पञ्जीकृतमस्ति, वस्तुतः तत्सर्वं भवति प्रतिभूतियोग्यम्। ततः केजरीवालस्य अधिवक्त्रा प्रतिभूतिराशिं प्रदाय सम्बद्ध न्यायिक प्रक्रियातः तदर्थं शैथिल्य प्रदानाय आवेदितं यत् न्यायालयेन स्वीकृतमपि। न्यायालयेन केजरीवालं 15,000 रूप्यकाणां व्यक्तिगत प्रतिभूतिराश्याधारेण 1,00,000 रूप्यकाणां प्रतिभूतिरक्षापत्रेण च न्यायिकं शैथिल्यमनुमोदितम्। परं ध्येयास्पदमेतत् यत् साम्प्रतमपि न्यायिकप्रकरणं निरन्तरं चलायमानमेव भवेत् अथा प्रवर्तन निदेशालयस्य अन्वेषणकार्यमपि निरन्तरं चलेदिति। वस्तुतः प्रवर्तन निदेशालयः पुनरपि केजरीवालं विरुध्य अधिसूचनां प्रकाश्य परिपृच्छार्थं तं दूरभाषं कर्तुमर्हति एव। सेवानिवृत्तः भारतीय प्राशासनिकाधिकारी नवनीत कुमार सहगल इत्यसौ प्रसारभारतीमण्डलस्य अध्यक्षपदं स्वीकृतवान्। चयनसमित्याः अनुशंसया तस्य नियुक्तिः राष्ट्रपति महोदयया अनुमोदिता। सहगल इत्यस्मै वर्षत्रयं यावत् अथवा 70 वर्षाणि यावत् नाम यदपि पूर्वं भवेत् अत्र समयसीमा मात्रं निर्धारितमेव। 88-29 शततमस्य वर्षस्य प्राशासनिकाधिकारी नवनीत सहगलः 35 वर्षाणां दीर्घकालं यावत् सेवां कृत्वा गतवर्षस्य मार्चमासे सेवानिवृत्तः अभवत्। तावत् ज्ञातव्यमेतत् यत् प्रसारभारत्याः अध्यक्षपदम् ए सूर्यकुमारस्य कार्यकालस्य समाप्तेः अनन्तरं रिक्तं स्थितमासीत्। प्रसार भारती देश का एक बहुत ही रिलायबल संदेशवाहक है। आम जन तक सही सूचनाएं पहुंचाना, आम जन तक सही खबरें पहुंचाना, ये प्रसार भारती का एक मुख्य उद्देश्य है। इसके साथ साथ जो जन कल्याणकारी कार्यक्रम हैं उसके बारे में भी हमारे जो नागरिक हैं उनको समय समय पर अवगत कराते रहना, और दूरदर्शन और रेडियो की एक बहुत बड़ी रीच है, बहुत बड़ी उसकी पहुंच है, उस पहुंच का सही समय पर खबरें पहुंचाने में उपयोग करने का प्रयास किया जाएगा और एक प्रोफेशनलिज्म लाने का प्रयास किया जाएगा। एज ए पब्लिक ब्रॉडकास्टर हमारा प्रसार भारती का ये कर्तव्य है कि वो सही और निष्पक्ष खबरें आम जन तक पहुँचाए, और यही हमारा प्रयास है।
कोल इंडिया लिमिटेड इत्येतेन सह मिलित्वा कृष्ण अंगार मंत्रालयेन स्वदेश स्तरीय विनिर्माण प्रवर्धनार्थं स्थानीय आपूर्तिकर्ति समर्थनार्थं च अनेके उपायाः कृताः सन्ति। गृहगत निर्मातृभ्यः स्वक्षमतां प्रदर्शयितुं CIL इत्यत्र विकासपरं योगदानं अभिलक्ष्य अनेके अवसराः प्रदीयमानाः सन्ति। ध्यातव्यमस्ति यत् वर्तमानकाले कोल इंडिया लिमिटेड इत्येतस्य पार्श्वे प्रायः 47,00,000+ यन्त्राणि सन्ति, यत्र प्रायः 41,00,000+ यन्त्राणि स्वदेशस्तरे निर्मितानि अतीव उन्नतानि अपि सन्ति इति। वुमेन्स प्रीमियर लीग इत्येतस्याः क्रिकेट प्रतिस्पर्धा मालिकायाः निर्णायकचक्रे RCB इत्येतद्दलम् अद्य विजयाय स्यात् समुद्यतम्। उपान्त्यचक्रे मुंबई इंडियंस इत्येतद्दलं 5 धावनांकैः पराजितवत् आसीत् एतद्दलम्। अद्य तावत् आयोक्ष्यमाणे निर्णायकद्वन्द्वे दिल्ली दलेन सह स्पर्धां खेलेत् एतद्दलम्। प्रियदर्शकाः अद्य प्रातः 7:30 भवन्तः वार्तावल्याः नवांकस्य पुनः प्रसारणं द्रष्टुमर्हन्ति इति वयं सर्वान् एव संस्कृतानुरागिजनान् स्मारयामः। संस्कृतं केवलं शास्त्राय ज्ञानाय न भवति, अपि तु प्रयोगाय भवति। संस्कृतं भाषारूपेणापि संस्कृतं प्रयोक्तव्यं, कलारूपेणापि संस्कृतं प्रयोक्तव्यम्। वहति विधि भूतं यारी द्वैकालं विदत्ता। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।